णम्या शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे आयुक्कामार्धसिद्धये। आयुकामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्धकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमम् नवमं पालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थे लभते विद्या धनाी लभते धनम्, पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद्गणपते स्तोत्रं षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः ॐ गणपतये नमः